श्रीहरये नमः। दशगा 46 विश्वरूपदर्शनम्। वृत्तं वियोगिनी। अयि देवपुरा किल त्वयि स्वयमुत्थानशये स्तनन्दये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरप्यदबालकैः समं त्वयि लीलानिरते जगत्पते फलसञ्जयवञ्जनक्रुधा तव मृद्भोजनमूचुरद्भगाः। अयि ते प्रलयावधौ विभो क्षिदितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेद् इति भीता जननी चुकोपसा। अयि दुर्विनयात्मगत्वया किमु मृत्सापतवत्स भक्षिता इति मातृगिरं चिरं विभो विततां त्वं प्रदिजन्त्यषे हसन्। अयि ते सकलैर्विनिश्चिते विमदिच्छेत् वदनं विदार्यता इति मातृविभत्सितो मुखं विकसत्पद्मनिभं व्यदारयः। अपि मृल्लवदर्शनोत्सुका जननीं तां बहुतर्पयन्निव पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनमम्बुदि क्वचिदभ्रं कुहचित् रसातलं मनुजा दनुजा क्वचित् सुराः ददृशे किं न तदा त्वदानने कलशाम्बुदिशायिनं पुनः परवैकुण्ठपदादिवासिनं स्वपुरश्च निजार्भगात्मकं कथिता त्वां न ददर्श सामुखे विकसद्भुवने मुखोदरे ननु भूयोऽपि तदा विदाननः। अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां बतातनोद् धृततत्त्वधियं तदा क्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम्। गोपिका जीवनस्मरणं गोविन्दा गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। श्रीहरये नमः। दशका 47 उलूखलबन्धनं। वृत्तं रथोदत्त। एकदा दधिविमातकारिणी मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्गमेत्य पपिवान् पयोधरौ अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिसृतं दर्तुमाशु जननी जगामते सामिपीतरसभङ्गसङ्कतक्रोधभारपरिभूतचेतसा मन्ददण्डमुपगृह्य पाटितं हन्ददेवदधिभाजनं त्वया उच्चलध्वनिदमुच्चगैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरवद्ददर्श सा सद्य एव दधिविस्तृतं क्षितौ वेदमार्गपरिमार्गितं वृषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृदिन्युलूखले दीयमाननवनीतमोतवे त्वां प्रगृह्य बत भीतिभावना बासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरो बन्धनाय रशनामुपाददे बन्धुमिच्छदियमेव सज्जनस्तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रशना गुणान् बहून् द्व्यङ्कुलोऽनमखिलं किलैक्षत विस्मितोत्स्मितसखी जनेक्षिता स्विन्नसन्नवपुषं निरीक्ष्यता नित्यमुक्तवपुरप्यहो हरे
बन्धमेव कृपयान्वमन्यताः स्थीयतां चिरमुलूखले खलेति आगता भवनमेव सा यदा प्रागुलूखलबिलान्दरे तदा सर्पिरर्पितमदन्नवास्थिताः यद्यपाशसुखमो विभो भवान् संयत किमु सपाशयानया एवमादिदिविजैरभिष्टुतो वातनाथः परिपाहि मां गदाद्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। श्रीहरये नमः। दशका 48 नळकूबर मणिग्रीव शापमोक्षं वृत्तं वंशस्थम्। मुदासुरौगैस्त्वमुदारसम्मदैः उदीर्य दामोदरेत्यभिष्टुतः मृदूदरस्वैरमुलूखले लगन् अदूरदो द्वौ ककुबावुदैक्षताः कुबेरसूनुर्नलकूबराभिदः परो मणिग्रीव इति प्रथां गतः महेशसेवादिगदः श्रियोन्मदौ चिरं किल त्वद्विमुखावखेलता सुरापगायां किल तौ मदोत्कटौ सुरापगायत् बहुयौवतावृतौ विवाससौ केलिपरौ सनारदः भवत्पदैकप्रवणो निरैक्षत बिया प्रियालोकमुपातवाससं पुरो निरीक्ष्याभिमदान्तचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिवृते कुतः सुखम् युवामवाप्तौ ककुबात्मतां चिरं हरिं निरीक्ष्यात पदं स्वमाप्नुतम् इतीरितौ तौ भवदीक्षणस्पृहां गतौ व्रजादे ककुबौ बभूवतुः अतन्द्रमिन्द्रद्रुयुगं तथावितं समेयुषा मन्दरगामिना त्वया तिरायितोलूखलरोधनिर्दुतौ चिराय जीर्णौ परिपातितौ तरु अपाजिशाखी द्वितयं यदा त्वया तदैव तद्गर्भत्तला निरेयुषा महात्विषा यक्षयुगेन तत्क्षणाद् अबाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमाद् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमा गदौ गदौ वृणानौ खलु भक्तिमुत्तमाम् तदस्तरूधारणदारुणारव प्रकम्बि सम्पादिनि गोपमण्डले विलज्जित त्वज्जननी मुखे क्षिणा व्यमोक्षि नन्देन भवान् विमोक्षतः महीरुहोर्मध्यगतो बदार्भगो हरे प्रभावादपरीक्षदोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदाद्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। श्रीहरये नमः। दशका 49 वृन्दावनप्रवेशं वृत्तम् उपेन्द्रवज्रा। भवत्प्रभावा हि गोपाः तरुप्रभादादिगमत्र गोष्ठे अहेतुमुत्पादगणं विशङ्क्य प्रयातुमन्यत्र मनोभितेनुः तत्रोपनन्दाभिद गोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्याः विदाय गौष्ठीनमथ क्षणेन त्वदन्विदत्वज्जननी निविष्ट गरिष्ठया नानुगता विचेलुः अनो मनोज्ञध्वनिदेनुबाली गुरप्रणादान्दरतो वधूभिः
भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायत मार्गदैर्घ्यम् निरीक्ष्य वृन्दावनमीश नन्दत्प्रसून कुन्दप्रमुखद्रुमौगम् अमोददाशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवागनिर्व्यूढनिवासभेदेषु अशेषगोपेषु सुखासिदेषु वनश्रियं गोपकिशोरपाळी विमिश्रित पर्यगलोकतास्त्वम् अरालमार्गागत निर्मलापा मरालकूजाकृत नर्मलापा निरन्तरस्मेर सरोजवक्त्रा कलिन्दकन्यां समलोकयस्त्वम् मयूरकेका शतलोभनीयं मयूखमाला शबलं मणीना विरिञ्जलोकस्पृशमुच्चशृङ्गैः गिरिं च गोवर्धनमैक्षतास्त्वम् समं ततो गोपकुमारकैस्त्वं समं ततो यत्र वनान्दमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवदीमिवैका तदा विदेस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोऽथ कुमारकैस्त्वं समीरगेहादिव पाहि रोगाद् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते श्रीहरये नमः दशका 50 वत्सासुर बकासुर वधम् वृत्तं हरिणी तरलमधुकृत् वृन्दे वृन्दावनेत मनोहरे पशुभः शिशुभिः साकं वत्सानुपालनलोलुपः हलधरः सखो देव श्रीमन् विचेरितद्धारयन् गवलमुरलीवेत्रं नेत्राभिरामत्तनुद्युति विहितजगदीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ संवत्सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिगं कमलापते विलसदुलभे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सगम् क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रदीक्षमुदीक्षितम् तमदच्चरणे बिभ्रद् बिभ्रामयन् मुहुरुच्चकैः कुहजन महावृक्षे चिक्षेपित क्षत जीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणम् निबद न च वक्षुण्ण क्षोणीरुहक्षत कानने दिवि परिमिलद्वृन्ताः वृन्तारगा कुसुमोत्करैः शिरसि भवतो हर्षाद् वर्षन्ती नाम तदा हरे सुरविलतमा मूर्धन्योर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तः बालैः सहेलं मुदैरय जडिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलाद् कुसुमनिगरसोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुदं प्रेक्षामासूर्भगं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम्
पिबति सलिलं गोपव्रादे भवन्तमभिद्रुतः सकिल निखिलन्नग्निप्रख्यं पुनर्द्रुतम् उद्वमन् दलयितुमगात्रोट्या कोट्या तदा शुभवान् विभो खलजनविदा चुञ्चुः चञ्जू प्रगृह्य ददारतम् सपदि सहजां सन्त्रष्टुं वा मृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् भगे सुमनो गणे किरदि सुमनो वृन्दं वृन्दावनाद्गृहं मय्यताः ललितमुरलीनादं दूरानिशम्य वधूजनैः त्वरिदमुपगम्याराद् आरूढमोदमुदीक्षितः जनितजननी नन्दानन्दः समीरणमन्दिर प्रतिदवसदे शौरे दूरीकुरुष्व ममामयान् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।